सत्यं वच्मि सत्यं वच्मि ऋतं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचानम् अवशिष्यम् अवपश्चात्ताहातो अवपुरस्ताहातो अवोत्तरात्ताहातो अवदक्षिणात्ताहातो अवचोर्ध्वात्ताहातो सर्वतो मां पाहि पाहि समन्तातो त्वं वामय स्वं चिन्मयः त्वमानन्दमय स्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयिलयमेषति सर्वं जगदिदं त्वयि प्रचेति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु वरोम् गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्मरणतरः अर्धेन्दुरं एतत् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्तरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् श्रीचंदः श्री महागणपतिर्देवता ओं गं गणपतये नमः ओं यो वैतां ब्रह्मणो वेद अमृतेनामृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुक्कीर्तिं प्रजादिदुः भागधेयेनैवैनं वृणेति ब्राह्मणपौरुषेय उद्धरेतु ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतीर्वै देवताः सा सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यो दिवे दिवे नमस्कुर्याना श्रीलं कीर्तये देतयेवता प्रीणाति पर्याप्याः अनन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्यै सर्वस्य जिच्यै सर्वमेव तेनाप्नोति सर्वं जयति दीर्घमायुः दीर्घायुष्मान् भव दीर्घसुमङ्गली भव తమసోమా జ్యోతిర్గమయ చీకటి నుండి వెలుగు వైపు